तुभ्यं नमः श्रीभुवनार्ति हराय नाथ, तुभ्यं नमः क्षितितलामल भूषणाय, तुभ्यं नमः श्रीजगत परमेश्वराय, तुभ्यं नमो जिनभवो दधि शोषणाय। हे भगवान चर, आप तीन लोक के कष्टों को दूर करने वाले हैं। आप भूमंडल के निर्मल भूषण हैं। आप तीनों लोकों के परमेश्वर हैं और जन्म जरा मृत्यु रूप संसार समुद्र से पार पहुंचने वाले आप ही हैं। अतः मैं आपको बार बार नमस्कार करता हूँ। वैद्य समूह, मैं वैद्य मयूर सुराना आपका सहर्ष स्वागत करता हूँ पारायण की इस श्रृंखला में। हमने कल निदान स्थान के दो अध्याय देखे थे पारायण में। अब हम आज निदान स्थान को संपन्न करेंगे। गुल्म निदान से लेकर बाकी के सभी निदान स्थान के अध्याय आज हमें पूरे करने हैं पारायण में। तो आइए पारायण की शुरुआत करते हैं आतुर रक्षा स्तोत्र से। कृत्याणां प्रतिघातार्थं तथा रक्षो वयस्य च रक्षा कर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां। नागापिशाच गंधर्वाः पितरो यक्ष राक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याग्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः। दिक्षु वस्तु निवासाश्चर पान्तु त्वां ते नमस्कृताः। पान्तु त्वान् मुनयो ब्राह्म्य दिव्या राजर्षयस्तथा। पर्वताश्चरैव नद्यश्चर सर्वा सर्वे च सागराः। अग्नि रक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च। सोमो व्यानिन् अपानन्ते पर्जन्या अभिरक्षतु। प्रत्यां ते वरुणो राजा समुद्रो नाभिमण्डलं। चक्षुसूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव। रेतस्वाप्याययन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा। वैश्वानरश्रपातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ। एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। तृतीयो अध्यायः अथातो गुल्मनिदानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। इह खलु पञ्चगुल्मा भवन्ति, तद्यथा वातगुल्माः, पित्तगुल्माः, श्लेष्मगुल्मो, निचयगुल्माः, शोणितगुल्म इति। एवं वादिनं भगवन्तम् आत्रेयम् अग्निवेश उवाच, कथम् इह भगवन् पञ्चानां गुल्माणां विशेष अभिजानीमहे। न हि विशेष विद्रोगाणाम् औषधविद अपि भीषक प्रशमन समर्थो भवति इति। तम उवाच भगवान् आत्रेयः, समुत्थान पूर्वरूप लिंग वेदना उपशय विशेषेभ्यो विशेष विज्ञानं गुल्माणां भवन्ति एषां च रोगाणाम् अग्निवेश। तत्तु खलु गुल्मेषु गुल्मेषुच्यमानं निबोध। यदा पुरुषो वातलो विशेषेण ज्वर वमन विरेचन अतिसाराणाम् अन्यतमेन कर्षणेन कर्षितो वातलम् आहारम् आहरति शीतं वा विशेषेण अतिमात्रम् अस्नेहपूर्वे वा वमन विरेचने पिबति अनुदीर्णां वा छर्दिम् उदरेति उदीर्णान् वातमूत्र पुरुषवेगात् निरुणद्धि अत्यशीतो वा पिबति नव ओदकम् अतिमात्रम् अतिसंक्षोभिना वा यानेन याति अतिव्यवाय व्यायामं मद्यशोकरुचिर्वा अभिघातं रुच्यति वा विषम आसनशयनस्थानचङ्क्रमणसेवी वा भवति अन्यद्वा किञ्चिद् एवं विधं विषम अतिमात्रं व्यायामजातम् आरभते तस्य अपचाराद् वातः प्रकोपम् आपद्यते। सप्रकोपितो वायुः महास्रोतो अनुप्रविश्य रोक्षात् कठिनीभूतम् आप्लुत्य पिण्डितो अवस्थानं करोति। हृदि बस्तो पार्श्वयोर्नाभ्यां वा सशूलम् उपजनयति। ग्रन्थिश्च अनेकविधान् पिण्डितश्च अवतिष्ठते। सपिण्डित्वात् गुल्म इति अभिधीयते। स मुहुरादमति मुहुरत् अल्पत्वम् आपद्यते। अनियत विपुला अनुवेदनश्च भवति चलत्वाद् वायोः।
मुहुः पिपीलिका संचार इव अंगेषु तोदभेद स्फुरण आयाम संकोच सुप्ति हर्ष प्रलय योदय बहुलः तद आतुरः सुच्चेव शंकुनेव च अभिसंविद्धमान आत्मना मन्यते अपि च दिवसान्ते ज्वर्यते शुष्यति च अस्यतम उच्छ्वासश्चोपरुद्यते रुष्यन्ति च अस्य रोमाणि वेदनायाः प्रादुर्भावे प्लीहाटोप अंतरकूजन अविपाक उदावर्त अंगमर्द मन्याशिरशूल शूल ब्रद्न रोगाश्च एन उपद्रवन्ति कृष्ण अरुण परुष त्वक नखनयन वदन मूत्र पुरुषश्च भवति निदानोक्तानि च अस्य न उपशेरते विपरीतानि च उपशेरत इति वातगुल्मः तैः एव तु कर्षणैः कर्षितस्य अम्ललवन कटुक क्षार उष्ण तीक्ष्ण सुप्त व्यायाम अन्न मध्य हरित कफ कफ लामलानां विदाहिनां च शाकधान्य मांसादीनाम् उपयोगात् अजीर्ण अध्यक्षणात् रोक्षानुगते चामाशय वमनम् अतिवेलं संधारणं वातातपौ च अतिसेवमानस्य पित्तंसह मारुतेन प्रकोपम् आपद्यते तत्प्रकोपितं मारुत आमाशय एकदेशे संवर्ततानेव वेदना प्रकार अनुपजनयति य उक्ता वातगुल्मे पित्तं तु एनं विदहति कुक्षो हि उदरसि कंठे च सविधीयमानः सधूमम् इव उद्गारम् उद्गिरत्य अम्लान्वितं गुल्म अवकाशश्च अस्य दह्यते दूयते धूप्यते ऊष्मायते स्विद्यति क्लिद्यति शिथिल एव स्पर्शासहो अल्परोमांश्च भवति ज्वरभ्रमधवतु पिपासा गरतालुमुखशोष प्रमोह विड्भेदाश्च एन उपद्रवन्ति हरित हरिद्रत्व नख नयन वदन मूत्र पुरुषश्च भवति निदान उक्तानि चस्य न उपशेरते विपरीतान्य उपशेरते इति पित्तगुल्मः तैव तु कर्षणैः कर्षितस्य अत्यशनाद् अतिस्निग्ध गुरु मधुर शीत अशनात् पिष्ट इक्षु क्षीर तिल माश गुड़ विकृति सेवनात् मंदक मद्यादि पानात् हरित हरितकाति प्रणयाद अनुप औदक ग्राम्य मांसाति भक्षणात् संधारणात् बुभुक्षस्य चाति प्रगाढम उदपानात् संक्षोभनाद् वा शरीरस्य श्लेष्मा सह मारुतेन प्रकोपम् आपद्यते तं प्रकोपितं मारुत आमाशय एकदेशे संवर्त्यतानेव वेदना प्रकारान् उपजनयति य उक्ता वातगुल्मे श्लेष्मा तु अस्य शीतज्वर अरोचक विपाक अंगमर्द हर्षरुद्रोग गच्छर्दि निद्रा आलस्य स्थैमित्य गौरव शिरोभिताप अनुपजनयति अपि च गुल्मस्य स्थैर्य गौरव काठिन्य अवगाढ सुप्ताः तथा कास श्वास प्रतिशायान राजयक्ष्माणं चाति प्रवृद्धः श्वैत्यं त्वक नख नयन वदन मूत्र पुरुषेषु उपजनयति निदानुक्तानि चस्य नोपशेरते विपरीतानि चोपशेरत इति श्लेष्म गुल्मः त्रिदोष हेतु लिंग सन्निपाते तु सन्निपातिकं गुल्मस् उपदिशन्ति कुशलाः स विप्रति सिद्धोपक्रमत्वाद् असाध्यो निचय गुल्मः शोणित गुल्मस्तु खलु स्त्रिया एव भवति न पुरुषस्य गर्भकोष्ठ आर्तव आगमन वैशेष्यात् पारतंत्रात् वैशारध्यात् सततम् उपचार अनुरोधाद्वा वेगान उदीराणात् वेगानुदीरणापुरन्धत्या आमगर्भे व अपि चिरपतिते अथवा अपि चिरप्रजातया ऋतौ वा वातप्रकोपण अन्ये से वमानायाः क्षिप्रं वातः प्रकोपम् आपद्यते स प्रकोपितो योनिमुखम् अनुप्रविश्य आर्तवम् उपरुन्नति मासि मासि तद् आर्तवम् उपरुध्यमानं कुक्षम् अभिवर्धयति तस्याः शूलकास अतिसार छर्दि अरोचक अविपाक अंगमर्द निद्रा आलस्य स्थैमित्य कफ प्रसेकाः सप उपाजयन्ति स्तनयोश्च स्तन्यम् ओष्टयोः स्तनमण्डलयोश्च कार्षण्यम् अत्यर्थं ग्लानिश्चक्षुषोः मूर्छारुल्लासः धूर्धः श्वयतुष्ट्रपादयोः एषच्चोद्गमो रोमराज्यः योन्याश्च चाटालत्वम् अपि च योन्या दुर्गन्ध्यम् अस्रावश्च उपजायते केवलश्चस्य गुल्मः पिण्डित एव स्पन्दते तां गर्भां गर्भिणीम् इति आहु मूढाः येषां तु खलु पञ्चानां गुल्माणां प्रागभिर्निर्वृत्तिरिमाणि पूर्वरूपाणि भवन्ति तद्यथा
अनन्य अभिलाषणम अरोचक अविपाकौ अग्निवैशम्यम विदाहु भुक्तस्य पाक काले च अयुक्त्या छर्दी उद्गारौ वात मूत्र पुरुष वेगाणाम च अप्रादुर्भावो प्रादुर्भूतानां च अप्रवृत्तिर ईषदागमनं वा वातशूल आटोप अंत्र कूजन अपरिहर्षणातिप वृत्तपुरुषता अबुभोक्षा दौर्बल्यम सौहित्यस्य च असहत्वम् इति सर्वेषु अपि खलु एतेषु गुल्मेषु न कश्चित् वातादृते सम्भवति गुल्मः तेषां सान्निपातिकम् असाध्यं ज्ञात्वा नैव उपक्रमेत् एकदोषजेतु यथा स्वम् आरम्भं प्रणयेत् संसृष्टांस्तु साधारणेन कर्मणो उपचरेत् यच्च अन्यद् अपि अविरुद्धम् अन्येत् तदपि अवचारयेद् भिषज्य गुरुलाघवम् उपद्रवाणां गुरु अनुपद्रवांस् त्वरमाणश्चिकित्सेत् जगन्यम् इतरान् त्वरमाणस्तु विशेषम् अनुरूपमाण कुल्मेषु अत्ययके कर्मणि वातचिकित्सितं प्रणयेत् स्नेहस्वेदौ वातहरौ स्नेह उपसंहितं च मृदुविरेचनं वस्तिंश्च आम्लवनमधुरांश्च रसान् युक्त्यावचारयेत् मारुतेः उपशान्ते स्वल्पेन अपि प्रयत्नेन शक्योऽन्योऽपि दोषो नियन्तुं गुल्मेषु इति भवति चात्र गुल्मीनाम् अनिलशान्तिरुपायै सर्वशो विधिवद् आचरितव्या मारुतेः अवजितेऽनुम् अन्यम् उदीर्णं दोषम् अल्पम् अपि कर्म निहन्यात् तत्र श्लोकः सङ्ख्यानिमित्तं रूपाणि पूर्वरूपम् अथापि च दिष्टं निदाने गुल्मानाम् एकदेशश्च कर्मणाम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने गुल्मनिदानं नाम तृतीयोऽध्यायः चतुर्थोऽध्यायः अथातः प्रमेयः निदानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः त्रिदोषकोपनिमित्ता विंशतिः प्रमेयः भवन्ति विकारश्च परे अपरिसङ्ख्येयः तत्र यथा त्रिदोषप्रकोपः प्रमेहान् अभिनिर्वर्तयति तथा अनुव्याख्यास्यामः इह खलु निदानदोषदुष्यविशेषेभ्यो विकारविघातभावाभावप्रतिविशेषा भवन्ति यदा हि एते त्रयो निदानविशेषाः परस्परम् न अनुबध्यात् अथवा कालप्रकर्षादबलीयांसु अथवा अनुबध्नन्ति न तदा विकार अभिनिर्वृत्तिः चिराद्वा अपि अभिनिर्वर्तन्ते तनवो वा भवन्ति अयथोक्तसर्वलिङ्गा वा विपर्यय विपरीताः इति सर्वविकार अविघातभावाभाव प्रतिविशेषा अभिनिर्वृत्तिर्हेतु भवति उक्तः तत्रैमे त्रयो निदानादिविशेषाः श्लेष्मनिमित्तानां प्रमेहानाम् अश्वभिर्निवृत्तिकरा भवन्ति तद्यथा हयनक यवनक चीनक उद्दालक नैषद उत्कट मुकुन्द महाव्रीहि प्रमोदक सुगन्धकानां नवानाम् अतिबेलम् अतिप्रमाणेन चोपयोगः तथा सर्पिष्मतां नवहरेणु माष सुप्याणां ग्राम्य अणुप औदकानां च मांसानां शाकतीलपललपिष्टान्न पायसकृशरा विलेपीक्षुविकाराणां क्षीरनवमद्यमन्ददधि द्रवमधुरतरुणप्रायाणां चोपयोगाः मृजाव्यायामवर्जनं स्वप्नशयन आसनप्रसङ्गाः यश्च कश्चिद्विधिरन्योऽपि श्लेष्ममेधोमूत्रसञ्जनाः स सर्वो निदानविशेषाः बहुद्रवाः श्लेष्मा दोषविशेषाः बहु अबद्धं मेधोमांसं शरीरजक्लेदाः शुक्रं शोणितं वसा मज्जा लसिका रसश्च ओजसङ्ख्यात इति दोषविशेषाः त्रयाणाम् एषां निदानादिविशेषाणां सन्निपाते क्षिप्रं श्लेष्माप्रकोपम् आपद्यते प्रागतिभूयस्त्वात् सप्रकोपितः क्षिप्रमेव शरीरे विसृप्तिं लभते शरीरशैथिल्यात् सविसर्पन् शरीरे मेधस्वे अवदितो मिश्रीभावं गच्छति मेधश्च एव बहु अबद्धत्वात् मेधसश्च गुणैः समानगुणभूयिष्ठत्वात् स मेधसा मिश्रीभवन् दूषयत्येन विकृतत्वात् स विकृतो दुष्टेन मेधसोपहितः शरीरक्लेदमांसाभ्यां संसर्गं गच्छति क्लेदमांसयोः अतिप्रमाण अभिवृद्धत्वात् स मांसे मांसपरदोषात् पूतिमांसपीडका शराविका कच्छपिकाद्या सञ्जनयति अप्रकृतिभूतत्वात् शरीरक्लेदं पुनर्दूषयन् पुत्रत्वेन परिणमयति मूत्रवहाणां च स्रोतसां वंशणवस्तिप्रभवाणां मेधक्लेद उपहितानि गुरूणि मुखानि असाध्य प्रतिरुध्यते ततः प्रमेहांस्तेषां स्थैर्यम् असाध्यां वा जनयति
स्थैर्यम् असाध्यतां वा जनयति प्रकृति विकृति भूतत्वात्। शरीरक्लेदस्तु श्लेष्ममेदो मिश्रः प्रविशन् मूत्राशयं मूत्रत्वम् आपद्यमानः श्लेष्मिकैः अभिर्दशाभिर्गुणैः उपसृज्यते वैषम्ययुक्तैः तद्यथा श्वेतशीत मूर्तपिच्छिल अच्छस्निग्धगुरु मधुरसान्द्रप्रसादमन्दैः तत्र येन गुणैः एकेन अनेकेन वा भूयस्तरम् उपसृज्यते तत्समाख्यं गौणं नाम विशेषं प्राप्नोति। ते तु खलु इमे दशप्रमेयः नामविशेषेण भवति तद्यथा उदकमेहश्च इक्षुवालिकारसमेहश्च सान्द्रमेहश्च सान्द्रप्रसादमेहश्च शुक्लमेहश्च शुक्रमेहश्च शीतमेहश्च सिकृतामेहश्च शणैर्मेहश्च आलालमेहश्च इति। ते दशप्रमेयाः साध्याः समानगुणमेधस्थानकत्वात् कफस्य प्राधान्यात् समक्रियत्वाच्च तत्र श्लोकाः श्लेष्मप्रमेयः विशेषविज्ञानार्थं भवन्ति। अच्छं बहु शीतं शीतं निर्गन्धम् उदकोपमं श्लेष्मकोपात् नरो मूत्रम् उदकमेहि प्रमेहति। अत्यर्थमधुरं शीतम् ईषत् पिच्छलमाविनं काण्ड इक्षुरससङ्काशं श्लेष्मकोपात् प्रमेहति। यस्य पर्युषितं मूत्रं सान्द्री भवति भाजने पुरुषं कफकोपेण तम् आहु सान्द्रमेहिनं। यस्य सहन्यते मूत्रं किञ्चित् किञ्चित् प्रसीदति सान्द्रप्रसादमेहीति तम् आहु श्लेष्मकोपताः। शुक्लं पिष्टनिभं मूत्रम् अभीक्ष्णं यः प्रमेहति पुरुषं कफकोपेण तम् आहु शुक्लमेहिनं। शुक्रावं शुक्रमिश्रं वा मुहुर्मेहति यो नरः शुक्रमेहिनाम् आहुस्तं पुरुषं श्लेष्मकोपताः। अत्यर्थमधुरं शीतं मूत्रं मेहति यो वृषं शीतमेहिनम् आहुस्तं पुरुषं श्लेष्मकोपताः। मूर्तान् मूत्रगतान् दोषान् उन्मेहति यो नरः सिकतामेहिनं विद्यात्तं नरं श्लेष्मकोपताः। मन्दं मन्दवेगं तु कृच्छ्रं यो मूत्र यच्छनैः शनैर्मेहिनम् आहुस्तं पुरुषं श्लेष्मकोपताः। तन्तुबद्धम् इव आलालं पिच्छलं यः प्रमेहति आलालमेहिनं विद्यात्तं नरं श्लेष्मकोपतः। इत्येते दशप्रमेहाः श्लेष्मप्रकोपनिमित्ता व्याख्याता भवन्ति। उष्ण अम्ल लवणक्षार कटुक अजीर्ण भोजन उपसेवनस्तथा अतितीक्ष्ण आतप अग्निसन्ताप श्रम क्रोध विषम आहारोपसेवनश्च तथाविध शरीरस्यैव क्षिप्रं पित्तं प्रकोपम् आपद्यते। तत्तु प्रकोपितं तथैव अनुपूर्व्या प्रमेह निमाणषट् क्षिप्रतरम् अभिनिर्वर्तयति। तेषामपि तु खलु पित्तगुणविशेषेण एव नामविशेषा भवन्ति तद्यथा क्षारमेहश्च कालमेहश्च नीलमेहश्च लोहितमेहश्च मञ्जिष्ठामेहश्च हरिद्रमेहश्च इति। ते षड्भिरेव क्षार अम्ललवणकटुक विश्रोषणैः पित्तगुणैः पूर्ववदुक्ता भवन्ति। सर्व एव ते याप्याः संसृष्टदोषमेधस्थान स्थानत्वात् विरुद्ध उपक्रमत्वाच्च इति। तत्र श्लोकाः पित्तप्रमेह विशेषविज्ञानार्थ भवन्ति। गन्धवर्णरसस्पर्शैर्यथा क्षारस्तथाविधं पित्तकोपात् नरो मूत्रं क्षारमेहि प्रमेहति। मसीवर्णम् अजस्रं यो मूत्रम् उष्णं प्रमेहति पित्तस्य परिकोपेण तं विद्यात् कालमेहिनं। चाशपक्षीनिभं मूत्रम् अम्लं मेहति यो नरः पित्तस्य परिकोपेन तं विद्यात् नीलमेहिनं। मिश्रं लवणम् उष्णञ्च रक्तं मेहति यो नरः पित्तस्य परिकोपेन तं विद्यात् रक्तमेहिनं। मञ्जिष्ठोदकसङ्काशं वृषं विश्रं प्रमेहति पित्तस्य परिकोपात् तं विद्यात् मञ्जिष्ठमेहिनं। हरिद्रोदकसङ्काशं कटुकं यः प्रमेहति पित्तस्य परिकोपात् तं विद्यात् हरिद्रमेहिनम्। इत्येते षट् प्रमेहाः पित्तप्रकोपनिमित्ता व्याख्याता भवन्ति। कषायकटुदिक्त ऋक्षलघुशीत व्यवाय व्यायाम वमन विरेचन अस्थापन शिरोविरेचन अतियोग संधारण अशन अभिघात अभिघात उपद्वेग उद्वेग शोक शोणिताति श्रीक जागरण विषमशरीर न्यास अणु उपसेवमानस्य तथाविध शरीरस्यैव क्षिप्रं वातः प्रकोपम् आपद्यते। स प्रकोपितस्तथा विदे शरीरे विसर्पन् यदा वसामादाय मूत्रवहाणि श्रोतांसि प्रतिपद्यते तथा वसामेहम् अभिनिर्वर्तयति। यदा पुनर्मज्जानं मूत्रस्तावकर्षति तदा मज्जमेहम् अभिनिर्वर्तयति। यदा तु लसिका मूत्राशये अभिवहत् मूत्रम् अनुबन्धं च्योतयति। लसिका अतिभूत्वात् विक्षेपणाच्च वायोः खलु अस्याति मूत्रप्रवृत्तिसङ्गं करोति। तदा समत्त इव गजः क्षरस्त्यजस्रं मूत्रं वेगं तं
अस्थिमेहिनम आचक्षते ओजः पुनर्मधुरस्वभावं तद्यदा रोक्षाद् वायुः कषायत्वेन अभिसंसृज्य मूत्राशयभिवहति तदा मधुमेहं करोति। इमां शातुराः प्रमेहान् वातजान् साध्यान् आचक्षते भिषजाः महात्तेकत्वात् विरुद्धोपक्रमत्वाच्च इति। तेषामपि पूर्ववद्गुणविशेषेण नाम विशेषा भवन्ति तद्यथा वसामेहश्च मज्जमेहश्च हस्तिमेहश्च मधुमेहश्च इति। तत्र श्लोका वातप्रमेह विशेषविज्ञानार्थ भवन्ति। वसामिश्रं वसाभं वा मुहुर्मेहति यो नरः वसामेहिनम् आहुस्तम् असाध्यं वातकोपधा मज्जानं सह मूत्रेण मुहुर्मेहति यो नरः मज्जमेहीनाम् आहुस्तम् असाध्यं वातकोपधा हस्तिमत्त इवाजस्रं मूत्रं क्षरति यो वृषं हस्तिमेहिनम् आहुस्तम् असाध्यं वातकोपधा कषाय मधुरं पाण्डु वृक्षं मेहति यो नरः वातकोपाद् असाध्यं तं प्रतियात् मधुमेहिनम्। इत्येते चत्वारः प्रमेहा वातप्रकोपनिमित्ता व्याख्याता भवति। एवं त्रिदोषप्रकोपनिमित्ता विंशतिः प्रमेहा व्याख्याता भवन्ति। त्रयस्तु खलु दोषाः प्रकोपितः प्रमेहाणाम् अभिनिर्वर्त इष्यन्तम् इमानि पूर्वरूपाणि दर्शयन्ति। तद्यथा जटिलीभावं केशेषु माधुर्यम् अस्य करपादयोः सुप्तता दाहौ मुखतालुकण्ठशोषं पिपासाम् आलस्यं मलं काये कायच्छिद्रेषुपदेहं परिदाहं सुप्तता च अङ्गेषु षट्पदपिपीलिकाणाम् अभि षट्पदपिपीलिकाभिश्च शरीरमूत्राभिसरणं मूत्रे च मूत्रदोषान् विस्रं शरीरगन्धं निद्रां तन्द्रां च सर्वकालमिति। उपद्रवास्तु खलु प्रमेहिनां तृष्णा अतिसार ज्वरदाह दौर्बल्य अरोचक अविपाकः पूति मांसपीडका अलजि विद्रध्यादयश्च तत्प्रसङ्गाद् भवन्ति। तत्र साध्यान् प्रमेहान् संशोधन उपशमनैर्यथा यथारहम् उपपादयंश्च चिकित्सेत् इति भवन्ति। चत्र गृध्नुम् अव्यवहार्येषु स्नानच्चङ्क्रमणाद्विषं प्रमेह क्षिप्रमेव क्षिप्रम् अभ्येति नीडद्रुम इव अण्डजाः मन्द उत्साहम् अतिस्थूलम् अतिस्निग्धं महाशनं मृत्युप्रमेहरूपेण क्षिप्रम् आदाय गच्छति। यस्तु आहारं शरीरस्य धातु साम्यकरं नरः सेवेते विविधश्च अन्यचेष्टास सुखमश्नुते। तत्र श्लोकः हेतुर्व्याधिविशेषाणां प्रमेहाणां च कारणं दोषधातुसमायोगो रूपं विविधमेव च। दशश्लेष्मकृता यस्मात् प्रमेहा षट् च पित्तजाः यथा च वायुश्चतुराः प्रमेहान् कुरुते बलि साध्य असाध्यविशेषाश्च पूर्वरूपाणि उपद्रवः प्रमेहाणां निदानेऽस्मिन् क्रियासूत्रं च भाषितम् इति। अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने प्रमेहनिदानं नाम चतुर्थोऽध्यायः। पञ्चमोऽध्यायः अथातः कुष्ठनिदानं व्याख्यास्यामः इति। अस्माः भगवान् आत्रेयः सप्तद्रव्याणि कुष्ठानां प्रकृतिर्विकृतिम् आपन्नानि भवन्ति। तद्यथा त्रयोदोष वातपित्तश्लेष्माणं प्रकोपणविकृताः तुष्याश्च शरीरधातुस्त्वक् मांसशोणित लसिकाश्चतुर्धा दोष उपघातविकृता इति। एतत् सप्तानां सप्तधातुकम् एव अङ्गतमाजननं कुष्ठानाम् अतः प्रभवाणि अपि निर्वर्तमानानि केवलं शरीरम् उपतपन्ति। न किञ्चित् अस्ति कुष्ठम् एकदोषप्रकोपनिमित्तम् अस्ति तु खलु समानप्रकृतीनामपि कुष्ठानां दोष अंशांशविकल्पा अनुबन्धस्थानविभागेन वेदनावर्णसंस्थान प्रभावाणां चिकित्सितविशेषः ससप्तविधो अष्टादशविधो अपरिसङ्ख्यविधो वा भवति। दोषा हि विकल्पनैः विकल्प्यमाणा विकल्पयन्ति विकारान् अन्यत्रासाध्यभावात् तेषां विकल्पविकारसङ्ख्यायेन अतिप्रसङ्गम् अभिसमीक्ष्य सप्तविधम् एव कुष्ठविशेषम् उपदेक्षामः। इह वातादिषु त्रिषु प्रकुपितेषु त्वगादिंश्चतुरः प्रदूषयत्यसु वाते अधिकतरे कपालकुष्ठम् अभिनिर्वर्तते पित्ते च ओदुम्बरं श्लेष्मणिमण्डलकुष्ठं वातपित्तयोरुष्यजीवं पित्तश्लेष्मणोः पुण्डरिकं श्लेष्ममारुतयोः सिद्धमकुष्ठं सर्वदोषाभिवृद्धौ काकणकम् अभिनिर्वर्तते। एवम् एष सप्तविधः कुष्ठविशेषो भवति। स च एष भूयस्तरतमाः प्रकृतौ विकल्पम् आणायां भूयसिं विकारविकल्पसङ्ख्यायाम् आपद्यते। तत्र इदं सर्वकुष्ठनिधानं समासेन उपदेक्षामः। शीत उष्णव्यत्यासं
समान अनुपूर्व्योपसेव्यमानस्य तथा संतर्पण अपतर्पण अव्यवहार्य व्यत्यासं मधुफानितं मत्स्य कूच मूलक काकमाची सतत अतिमात्रम अजीर्णे च समश्नुतः चिलिचिमं च पयसा हयनक यवक चीनक उद्दालक कोरदूषप्रायाणि च अन्नानि क्षीरदधितक्र कोलकुलत्थ माशात्सी कुसुमस्नेहवन्ति एतैः एव अतिमात्रं सुहितस्य च व्यवाय व्यायाम संताप संतापानृत्योपसेवमानस्य भय श्रम संतापोः हतस्य च सहसा शीतोदकम् अवतरतः विदग्धं च आहारजातम् अनुलिख्य विधाहीन्यभ्यवहरतः छरदिं च प्रतिघ्नतः स्नेहांशतिचरतः त्रयो दोषाः युक्पत्प्रकोपम् आपद्यन्ते त्वगादयश्चत्वारः शैथिल्यम् आपद्यन्ते तेषु शिथिलेषु दोषाः प्रकोपितः स्थानम् अधिगम्यं सन्तिष्ठमाणास्तेन एव त्वगादीन् दुष्यन्ताः कुष्ठान्न अभिनिर्वर्तयन्ति तेषाम् इमानि पूर्वरूपाणि भवन्ति तद्यथा अस्वेदनम् अतिस्वेदनं पारुष्यम् अतिश्लक्ष्णता वैवर्ण्यं कण्डुर्निस्तोदाः सुप्तता परिदाहाः परिहर्षो लोमहर्षाः खरत्वमुष्यमायणं गौरवं श्वयतु विसर्पगमनं अभीक्षणं च काये काये छिद्रेषुपदेहाः पक्वदग्धदष्टभग्न शत उपस्खलितेषु अतिमात्रं वेदना स्वल्पानाम् अपि च व्रणानां दुष्टिसंरोहणं चैति ततो अनन्तरं कुष्ठानि अभिनिर्वर्तयन्ते तेषाम् इदं वेदनावरणसंस्थानप्रभावनामविशेषविज्ञानं भवति तद्यथा रुक्ष अरुणपुरुषाणि विषं विसृतानि खरपर्यन्तानि तनुत्युद्धृतबहिस्तनूनि सुप्तवस्सुप्तानि रुषितलोमाचितानि निस्तोदबहुलानि अल्पकण्डुदाहपूयलसिका अन्य आशुगति समुत्थानान्य अशुभेदानि जन्तुमन्ति कृष्ण अरुणकपालवर्णानि च कपालकुष्ठानि इति विद्यात् ताम्राणि ताम्रखररोमराजिभिर अवनद्धानि बहलानि बहुबहलपूयरक्तलसिकानि कण्डुक्लेदकोथदाहपाकवन्ति आशुगति समुत्थानभेदिनि ससन्तापक्रिमिणि पक्व उदुम्बरफलवर्णानि उदुम्बरकुष्ठानि इति विद्यात् स्निग्धानि गुरुणि उत्सेदवन्ति श्लक्षस्थिरपीतपर्यन्तानि शुक्लरक्तावभासानि शुक्लरोमराजिस्सन्तानानि बहुबहलशुक्लपिच्छिलस्राविणि बहुक्लेदकण्डुक्रिमिणि सक्तगतिसमुत्थानभेदिनि परिमण्डलानि मण्डलकुष्ठानि विद्यात् परुषाणि अरुणवर्णानि बहि अन्तःश्रावाणि नीलपीतताम्र अवभासानि आशुगतिसमुत्थानानि अल्पकण्डुक्लेदकृमिणि दाहभेदनिस्तोदबहुलानि शुक उपहतं वेदना अणुवेदनानि उत्सन्नम् अध्यानि तनूर्पर्यन्तानि कर्कशपीडकाचितानि दीर्घपरिमण्डलान्योरुह्यजिह्वा जिह्वाकृतीनि रुह्यजिह्वाणि इति विद्यात् शुक्लरक्तावभासानि रक्तपर्यन्तानि रक्तराजि शिरासन्तत अन्युत्सेधवन्ति बहुबहलरक्तपूयलसिकाणि कण्डुक्रिमिदाहपाकवन्त्याशुगतिसमुत्थानभेदिनि पुण्डरीकपलाशसङ्काशानि पुण्डरीकाणि इति विद्यात् परुष अरुणानि विशीर्णबहिस्तन्युन्यतः स्निग्धानि शुक्लरक्तावभासानि बहुन्यल्पवेदना अल्पकण्डुदाहपूयलसिकाणि लघुसमुत्थान अल्पभेदक्रिमिणि अलाभूपुष्पसङ्काशानि सिद्मकुष्ठानि इति विद्यात् काकनन्तिका वर्णान्यादौ पश्चात्तु सर्वकुष्ठलिङ्गसमन्वितानि पापीयसा सर्वकुष्ठलिङ्गसम्भवेन अनेकवर्णानि काकनानि इति विद्यात् तानि असाध्यानि साध्यानि पुनरितराणि तत्र यद् असाध्यं तत् साध्यतां नातिवर्तते साध्यं पुनः किञ्चित् साध्यताम् अतिवर्तते कदाचित् अपचारात् साध्यानि हि षट्काकनकवर्जानि चिकित्स्यमानानि अपचारतो वा दोषैः अभिषन्दमानानि असाध्यताम् उपयान्ति साध्यानाम् अपि हि उपेक्षमानानां त्वक्मांसशोणितलसिका कोथ क्लेदसंस्वेदजः क्रिमयो अभिमूर्छन्ति ते भक्षयन् त्वगादीन् दोषाः पुनर्दुष्यन्त इमान् उपद्रवान् पृथक् पृथक् उत्पादयन्ति तत्र वातः शाव अरुणवर्णं परुषताम् अपि च रोक्षशूलशोषतोदवेपतु हर्षसङ्कोच आयासस्तम्भसुक्तिभेदभङ्गान् पित्तं दाहस्वेद कोथास्रावपाकरागान्
श्लेष्मात्वस्य श्वैत्य शैत्य कंडुस्थैर्य गौरव उत्सेद उपस्नेह उपलेपान क्रिमयस्तु त्वगादिश्चतुरः शिराः स्नायुश्च अस्थीनि अपि च तरुण्याद् अते अस्यां च एव अवस्थायाम् उपद्रवाः कुष्ठिनं स्पृशन्ति तद्यथा प्रस्रवणम् अङ्गभेदाः पतनानि अङ्ग अवयवानां तृष्णा ज्वर अतिसार दाह दौर्बल्य अरोचक अविपाकश्च तथा विधम असाध्यं विद्यादिति भवन्ति च अत्र साध्योऽयमिति यः पूर्वं नरो रोगम् उपेक्षते स किञ्चित् कालमसाध्य मृत एव अवबुध्यते यस्तु प्रागेव रोगेभ्यो रोगेषु तरुणेषु वा भेषजं कुरुते सम्यक् स चिरं सुखमश्रुते यथा हि अल्पेन यत्नेन छिद्यते तरुणस्तरुः स एव अतिप्रवृद्धस्तु छिद्यते अतिप्रयत्नतः एवमेव विकारोऽपि तरुणा साध्यते सुखं विवृद्धः साध्यते कृच्छ्रात् असाध्यो वापि जायते तत्र श्लोकाः संख्याद्रव्याणि दोषाश्च हेतवः पूर्वलक्षणं रूपाणि उपद्रवश्च उक्ताः कुष्ठानां कौष्टिके पृथक् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने कुष्ठनिदानं नाम पञ्चमोऽध्यायः षष्ठोऽध्यायः अथातः शोषनिदानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः इह खलु चत्वारि शोषस्य आयतनानि भवन्ति तद्यथा साहसं सन्धारणं क्षयो विषमाशनम् इति तत्र साहसं शोषस्य आयतनम् इति यदुक्तं तदनुव्याख्यास्यामः यदा पुरुषो दुर्बलो हि सन् बलवत्ता सह विगृह्णाति अतिमहता वा धनुषा व्याच्छति जलपति वा अपि अतिमात्रं वा भारम् उद्वहति अप्सु वा प्लवते च अतिदूरम् उत्सादनम् अपधार्तने वा अतिप्रगाढम् आसेवते अतिप्रकृष्टं वा अध्वनं द्रुतम् अभिपतति अभिहन्यते वा अन्यद्वा किञ्चित् एवं विधं विषमम् अतिमात्रं वा व्यायामजातम् आरभते तस्य अतिमात्रेण कर्मण उरः क्षण्यते तस्य उरः क्षतम् उप्लवते वायुः स तत्र अवस्थितः श्लेष्माणम् उरः स्थानम् उपसंगृह्य पित्तञ्च दूषयन् विहरत्य ऊर्ध्वम् अधस्तीर्यक च तस्य योरंशः शरीरसन्धिन् आविशति तेनास्ति जृम्भा अङ्गमर्दो ज्वरश्च उपजायते यस्तु आमाशयम् अभ्युपैति तेन रोगा भवन्ति उरस्य अरोचकश्च यः कण्ठम् अभिप्रपद्यते कण्ठस्तेन उद्भुंस्यते स्वरश्च अवसीदति यः प्राणवहाणि श्रोतांसि एव इति तेन श्वासः प्रतिशायश्च जायते यः शिरस्य अवतिष्ठते शिरस्तेन उपहन्यते ततः क्षणानश्चैव उरस विषमगतित्वाच्च वायोः कण्ठस्य च उद्ध्वंसनात् कासः सततम् अस्य सञ्जायते सकासप्रसङ्गात् उदरसि सकासप्रसङ्गात् उरसि क्षते शोणितं ष्ठिवति शोणितागमनाच्चस्य दौर्बल्यम् उपजायते एवम् एते साहसप्रभवाः साहसिकम् उपद्रवः स्पृशन्ति ततः स उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशुष्यति तस्मात् पुरुषोम् अतिमतिमान बलम् आत्मनः समीक्ष्य तद् अनुरूपाणि कर्माणि आरभेत कर्तुं बलसमाधानां हि शरीरं शरीरमूलश्च पुरुष इति भवति चात्र साहसं वर्जयेत् कर्म रक्षयेत् जीवितम् आत्मनः जीवन हि पुरुषस्तिष्ठं कर्मणा फलमश्नुते सन्धारणं शोषस्य आयतनम् इति यदुक्तं तद् अनुव्याख्यास्यामः यदा पुरुषो राजसमीपे भर्तुः समीपे वा गुरोर्वा पादमूले द्यूतसमम् अन्यं वा सतां समाजं श्रीमध्यं वा समनुप्रविश्य यानेर्वा अप्युच्छावच्चरे भियान् भयात् प्रसङ्ग आदिमत्वात् घृणित्वाद् वा निरुण्याद् गतान् वातमूत्रपुरिषवेगान् यदा तस्य सन्धारणाद् वायुः प्रकोपम् आपद्यते सप्रकृतः पित्तश्लेष्माणौ समुद्दीर्यो ऊर्ध्वम् अधस्थीर्य च विहरति ततश्च अंशविशेषेण पूर्ववत्शरीर अव्यवविशेषं प्रविश्य शूलम् उपजनयति भिनत्ति पुरुषं शोषयति वा पार्श्वे च अतिरुजति अंसावं मुद्गाति कण्ठम् ऊरश्च अवधमति शिरश्चोपहन्नति कासं श्वासं ज्वरं स्वरभेदं प्रतिशायं च उपजनयति ततः स उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशुष्यति तस्मात् पुरुषो मतिमान आत्मनः शारीरेषु एव योगक्षेमकरेषु प्रयतेत विशेषेण शरीरं हि अस्य मूलं शरीरमूलश्च पुरुषो भवति चात्र सर्वमन्यत् परित्यज्य शरीरम् अनुपालयेत् तदभावे हि भावानां सर्वभावा शरीरिणां क्षयः शोषस्य आयतनम् इति यदुक्तं तदनुव्याख्यास्यामः यदा पुरुषो अतिमात्रं
शोकचिंता परिगत हृदयो भवति ईर्ष्या उत्कंठा भयक्रोधादिभिर्वा समाविश्यते कृशोवासन रुक्षान्नपानसेवी भवति दुर्बल प्रकृतिर अनाहारो अल्पाहारो वा भवति तदा तस्य हृदयस्थायिरसक्षयम् उपैति सतस्य उपक्षयात् शोषं प्राप्नोति अप्रतिकाराच्च अनुबध्यते यक्ष्मणा यथा उपदेक्ष्यमाणरूपेण यदा वा पुरुषो अतिहर्षात् अतिप्रसक्तभावाः स्त्रीषु अतिप्रसङ्गम् आरभते तस्य अतिमात्रप्रसङ्गात् रेतः क्षयमेति क्षयमपि च उपगच्छति रेतसि यदि मनः स्त्रीभ्यो नैवास्य निवर्तते तस्य च अतिप्रणीतसङ्कल्पस्य मैथुनम् आपद्यमानस्य न शुक्रं प्रवर्तते अतिमात्रोपक्षीणरेतसत्वात् तथा अस्य वायुर् व्यायच्छमाणशरीरस्य एव धमनिः अनुप्रविश्य शोणितवाहिनस्ताभ्या शोणितं प्रच्यावयति तच्छुक्रशयादस्य पुनः शुक्रमार्गेण शोणितं प्रवर्तते वात अनुसृतिलिङ्गम् अथ अस्य शुक्रशयात् शोणितप्रवर्तनाच्च सन्धयः शिथिलीभवन्ति रुक्षम् उपजायते भूयाः शरीरं दौर्बल्यम् आविशति वायुप्रकोपम् आपद्यते सप्रकोपितो वशिकं शरीरम् अनुसर्पत् उदीर्य श्लेष्मपित्ते परिशोषयति मांसशोणिते प्रच्छावयति श्लेष्मपित्ते संरुजति पार्श्वे अवमृद्गात्यंसौ कण्ठम् उध्वंसति शिराः श्लेष्माणाम् उपत्क्लेश्य प्रतिपूरयति श्लेष्मणा सन्धेश्च प्रपीडयन् करोति अंगमर्द अरोचक अविपाकौ च पित्तश्लेष्मोत्क्लेशात् प्रतिलोम गतत्वाच्च वायुः ज्वरं कासं श्वासं स्वरभेदं प्रतिशायं च उपजनयति सकास प्रसंगात् उरसिक्षते शोणितं ष्ठिवति शोणितगमनाच्च अस्य दौर्बल्यम् उपजायते ततस उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशोष्यति तस्मात् पुरुषो मतिमान आत्मनः शरीरम् अनुरक्षत् शुक्रम् अनुरक्षेत् परा हि एषा फलनिर्वृत्तिरहारस्यैति भवति चात्र आहारस्य परं धाम शुक्रं तद्रक्षम् आत्मनः क्षयो यस्य बहून् रोगान् मरणं वाणी यच्छति विषमाशनं शोषस्य आयतनम् इति यदुक्तं तदनुव्याख्यास्यामः यदा पुरुषः पाणाशनभक्षलेयोपयोगान् प्रकृतिकरणसंयोगराशिदेशकाल उपयोगसंस्था उपशय विषमाणा सेव्यते यदा तस्य तेभ्यो वातपित्तश्लेष्मणौ वैषम्यम् आपद्यन्ते ते विषमः शरीरम् अनुसृत्य यदा श्रोतांसाम् अयनमुखाणि प्रतिवार्यावतिष्ठन्ते तदा जन्तुर्यदा आहारजातम् आहरति तत्तदस्य मूत्रपुरुषम् एव उपजायते भूयिष्ठं न अन्यस्तथा शरीरधातुः स पुरुष उपष्टम्भात् वर्तयति तस्माच् शुष्यतो विशेषेण पुरुषम् अनुरक्षं तथा अन्येषाम् इति कृशदुर्बलानां तस्यानाम् अप्यायमानस्य विषम आशनोपचिता दोषाः पृथक् पृथक् उपद्रवैः युञ्जन्तो भूयः शरीरम् उपशोषयन्ति तत्र वातः शूलम् अङ्गमर्दं कण्ठोध्वंसनं पार्श्वसंरुजनं अंसावमर्दं स्वरभेदं प्रतिशायं च उपजनयति पित्तं ज्वरम् अतिसारम् अन्तर्दाहं च श्लेष्मा तु प्रतिशायं शिरसो गुरुत्वम् अरोचकं कासं च सकासप्रसङ्गात् उरसिक्षते शोणितं निष्ठिवति शोणितगमनाच्च अस्य दौर्बल्यम् उपजायते एवम् एते विषम आशन उपचितास्त्रयो दोषा राजयक्ष्मणाम् अभिनिर्वर्तयन्ति स तैः उपशोषणैः उपद्रवैः उपद्रुतः शनैः शनैः शुष्यति तस्मात् पुरुषो मतिमानं प्रकृतिकरणसंयोगराशिदेशकालोपयोगसंस्था उपशयादि विषम आहारम् आहरेत् भवति चत्र हिताशी स्यात् मिताशी स्यात् कालभोजी जितेन्द्रियः पश्यन् रोगान् बहून् कष्टान् बुद्धिमान् विषमाशनात् एतैः चतुभिः शोषस्य आयतनैः उपसेवितैः वातपित्तश्लेष्मणः प्रकोपम् आपद्यन्ते ते प्रकोपिता नानाविधैः उपद्रवैः शरीरम् उपशोषयन्ति तं सर्वरोगाणां कष्टत्वं वादराज्ययक्ष्माणाम् आचक्षते भिषजः यस्माद् पूर्वम् आसीत् गतवतः सोमस्य उङ्गारजस्य तस्माद् राजक्ष्मेति तस्य माणि पूर्वरूपाणि भवन्ति तद्यथा प्रतिशायाः क्षवथूर्भीक्षणं श्लेष्मप्रसेकाः मुखमाधुर्यम् अनन्नाभिलाषाः अन्नकाले च आयासः दोषदर्शनं दोषेषु एव अल्पदोषेषु वा भावेषु पात्र उदक अन्नसूप अपूप उपदंश परिवेशकेषु
भुक्तवस्त्रस्य रुल्लासः तथा उल्लेखनम् अपि आहारस्य अन्तरान्तरा मुखस्य पादयोश्च शोफः पाण्योश्च वेक्षणम् अत्यर्थम् अक्ष्णोः श्वेताभासता च अतिमात्रम् बहवोश्च प्रमाणजिज्ञासा श्रीकामता निर्घृणित्वं विभत्सदर्शनता च अस्य काये स्वप्ने च भिक्षणं दर्शनं अनुदकानाम् उदकस्थानानां शून्यानां च ग्रामनगरनिगमजनपदानां शुष्कदग्धभग्नानां च वनानां कृकलासमयूरवानरशुकसर्पकाकोलुदकादिभिः संस्पर्शम् अधिरोहणं यानं वा श्व उष्ट्रखरवराहैः केशास्तिभस्म तुषाङ्गारराशीनां च अधिरोहणम् इति शोषपूर्वरूपाणि भवन्ति। अथ ऊर्ध्वम् एकादशरूपाणि तस्य भवन्ति तद्यथा शिरसः परिपूर्णत्वं कासश्वासस्वरभेदः श्लेष्मणश्छर्दनं शोणितनिष्ठीवनं पार्श्वसंरोचनम् अंसावमर्दः ज्वरः अतिसारः अरचो अरोचकश्च इति तत्र परीक्षणबलमांसक्षूणितो बलवान् जातरिष्टाः सर्वैः अपि शोषलिङ्गैः उपद्रुतः साध्योज्ञेयः बलवान् उपचितो हि सहत्वात् व्याध्यौषधबलस्य कामं सुबहुलिङ्गो अपि अल्पलिङ्ग एव मन्तव्यः दुर्बलं तु अतिक्षीणबलमांसशोणितम् अल्पलिङ्गम् अजातारिष्टम् अपि बहुलिङ्गं जातारिष्टञ्च विद्यात् असहत्वाद् व्याधि औषधबलस्य तं परिवर्जयति क्षणेन एव हि प्रादुर्भवन्ति अरिष्टानि अनिमित्तश्च अरिष्टप्रादुर्भाव इति। तत्र श्लोकः समुत्थानञ्च लिङ्गञ्च य शोषस्य अवबुध्यते पूर्वरूपं तत्त्वेन स राज्ञा कर्तुमर्हति इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने शोषनिदानं षष्ठोऽध्यायः। सप्तमोऽध्यायः अर्थात् उन्मादनिधानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। इह खलु पञ्च उन्मादा भवन्ति तद्यथा वातपित्तकफसन्निपातगन्तु आगन्तुनिमित्ताः तत्र दोषनिमित्ताश्चत्वारः पुरुषाणाम् एवं विधानां क्षिप्रम् अभिनिर्वर्तयन्ते तद्यथा भीरूणाम् उपक्लिष्टसत्त्वानाम् उत्सन्नदोषाणां समलविकृत उपहितानि अनुचितानि आहारजातानि वैषम्ययुक्तेन उपयोग विधेन उपयुज्यानां तन्त्रप्रयोगम् अपि विषमम् आचरतमान्याश्च शरीरचेष्टा विषमः समाचरताम् अत्युपक्षीणदेहानां व्याधिवेग समुद्गम अभितानाम् उपहतमनसां वा कामक्रोधलोभहर्षभयमोह आयास शोकचिन्ता उद्वेगादिभिः भूयोः अभिघातव्याहतानां वा मनस्य उपहते बुद्धौ च प्रचलिताम् अभ्युदीर्णा दोषाः प्रकुपिता हृदयम् उपसृत्य मनोवहानि श्रोतांसि अवृत्य जनयन्ति उन्मादम्। उन्मादं पुनर्मनोबुद्धिसंज्ञा ज्ञानस्मृतिभक्ति शीलचेष्टा आचारविभ्रमं विद्यात् तस्यमाणि पूर्वरूपाणि तद्यथा शिरसः शून्यता च चक्षुषोराकुलता स्वनः कर्णयोः उच्छ्वासस्याधिक्यम् अस्य संश्रवणम् अनन्नाभिलाष अरोचक अविपाकः हृद्ग्रहः ध्यान आयाससम्मोहोद्वेगाश्च स्थाने सततं लोमहर्षः ज्वरश्च भीक्षणम् उन्मत्तचित्तत्वम् उदर्दित्वम् अर्दिताकृतिकरणं च व्याधेः स्वप्ने च अभीक्षणं दर्शनं भ्रान्तचलितानवस्थितानां रूपाणां प्रशस्तानां च तिलपीडकचक्राधिरोहणं वातकुण्डलिकाभिश्च उन्मन्थनं निमज्जनञ्च कलुषाणाम् अम्बसामा वर्ते चक्षुषोश्च अपसर्पणम् इति दोषनिमित्तानाम् उन्मादानां पूर्वरूपाणि भवन्ति। ततो अनन्तरम् एवम् उन्माद अभिनिर्वृत्तिरेव तत्र इदम् उन्मादविशेषविज्ञानं भवति तद्यथा परिसरणं मजस्रम् अक्षिभ्रुव ओष्टांस अनुग्रह हस्तपादाङ्गविक्षेपणं कस्मात् सततम् अनियतानां च गिराम् उत्सर्गः फेनागमनम् अस्यात् अभीक्षणं स्मितहसितनृत्यगीतवादित्रसंप्रयोगाश्च स्थाने वीणा वंशशङ्खशम्यातालशब्दानुकरणमस्ताम्ना यानमयानैः अलङ्करणम् अलङ्कारिकैः द्रव्यैः लोभश्च अव्यवहार्येषु अलब्धेषु लब्धेषु च अवमानस्तीव्रमात्स्यं च कार्श्यं पारुष्यम् उत्पिण्डिता अरुणाक्षता वात उपशय विपर्यासाद् अनुपशयता च इति वात् उन्मादलिङ्गानि भवन्ति। अमर्षः क्रोधः संरम्भश्च स्थाने शस्त्रलोष्ट्र
कशाकाष्ठमुष्टिर अभिरव्य हननम स्वेषां परेषां वा अभिद्रवणं प्रच्छाय शीत उदकान्नाभिलाषः संतापश्च अतिवेलं ताम्रहरिता हरिद्रसंरभताक्षता पित्त उपशय विपर्यासद अनुपशयता च इति पित्त उन्मादलिंगानि भवन्ति। स्थानभेदेकदेशे तूष्णीभावः अल्पशङ्खचङ्क्रमणं लालाशृङ्गाणकस्रवणम् अनन्नाभिलाषः रहस्कारमता विभत्स्त्वं शौचद्वेषः स्वप्ननित्यता श्वेतुरानने शुक्लस्तिमितम् अलोपदिग्धाक्षत्वं श्लेष्म उपशय विपर्यासद अनुपशयता च इति श्लेष्म उन्मादलिंगानि भवन्ति। त्रिदोषलिङ्गसन्निपाते तु सन्निपातिकं विद्यात् तम् असाध्यम् आचक्षते कुशलः। साध्यानां तु त्रयाणां साधनानि स्नेहस्वेद वमन विरेचन अस्थापन अनुवासन उपशमननः नस्तः कर्म धूम धूपन अञ्जन अवपीड प्रधमन अभ्यंग प्रदेह परिषेक अनुलेपन वदबन्धानाव अवरोधन वित्रासन विस्मापन विस्मारणं अपतर्पण शिराव्यधनानि भोजनविधानां च यथास्वं युक्त्या यच्च अन्यदपि किञ्चित् निदान विपरीतम् औषधं कार्यं तदपि स्यादिति भवति च। अत्र उन्मादान् दोषजान् साध्यान् साधयेद् भिषगुत्तमाः अनेन विधियुक्तेन कर्मणा यत् प्रकीर्तितं यस्तु दोषनिमित्तेभ्य उन्मादेभ्य समुत्थान पूर्वरूपलिङ्गवेदना उपशय विशेषसमन्वितो भवति उन्मादस्तम् आगन्तुम् आचक्षते। केचित् पुनः पूर्वकृतं कर्मापर शस्तम् इच्छन्ति तस्य निमित्तं तस्य च हेतुः प्रज्ञा अपराध एव इति भगवान् पुनर्वसुवात्रेयः प्रज्ञा अपराधात् भयं देवर्षि पितृगन्धर्व यक्ष राक्षस पिशाच गुरु वृद्ध सिद्ध आचार्य पूज्यान् अवं मत्या हितान्य आचरति अन्यद्वा किञ्चित् एवं विधं कर्मा प्रशस्तम् आरभते तम् आत्मना हतम् उपघन्तो देवादयः कुर्वन्त्य उन्मत्तं। तत्र देवादिप्रकोपनिमित्तेन आगन्तुकोन्मादेन पुरस्कृतस्य इमानि पूर्वरूपाणि भवन्ति तद्यथा देवगोब्राह्मणा अतपस्वेविन् देवगोब्राह्मणतपस्विन्नां हिंसारुचित्वं कूपनत्वं नृशंसाभिप्रायता अरतिः ओजोवर्णच्छायाबल वपुषाम् उपतप्तिः स्वप्ने च देवादिर्भर्त्सनं प्रवर्तनं चेति ततो अनन्तरम् उन्माद अभिनिर्वृत्तिः। तत्र अयम् उन्मादकराणां भूतानाम् उन्माद इष्यताम् आरम्भविशेषो भवति तद्यथा अवलोकयन्तु देवा जनयति उन्मादं गुरुवृद्धसिद्धमहर्षयो अभिशपन्तः पितरो दर्शयन्तः स्पृशन्तु गन्धर्वाः समाविशन्तु यक्षः राक्षसा सत्त्वाम गन्धमाग्नप्रपयन्तः पिशाचः पुनरारुह्यो वाहयन्तः तस्यमाणि रूपाणि भवन्ति तद्यथा अत्यात्मम् अलवीर्य पौरुष पराक्रमग्रहणधारणस्मरणज्ञानवचन विज्ञानानि अनियतश्च उन्मादकालः उन्मादि यश्रुताम् अपि खलु देवऋषि पितृगन्धर्वयक्ष राक्षसपिशाचानां गुरुवृद्धसिद्धानां वा येषु अन्तरेषु भिगमनीयाः पुरुषा भवन्ति तद्यथा पापस्य कर्मणः समारम्भे पूर्वकृतस्य वा कर्मणः परिणामकाले एकस्य वा शून्यगृहवासे चतुष्पथाधिष्ठाने वा सन्ध्याबेलायां प्रयतभावे वा पर्वसन्धिषु वा मिथुनीभावे रजस्वराभिगमने वा विगुणे वा अध्ययन बलिमङ्गलहोमप्रयोगे नियतं व्रतब्रह्मचर्यभङ्गे वा महाहवे वा देशकुलपुरविनाशे वा महाग्रह उपगमने वा स्त्रिया वा प्रजननकाले विविधभूताशु शुभाशुभस्पर्शने वा वमनविरेचन रुधिरस्रावे अशुचेर प्रयतस्य वा च इत्येव अयतनम् अभिगमने वा मांसमधु तिलगुडमध्योच्छिष्टे वा दिग्वाससे वा निशि नगरनिगमचतुष्पथोपवनश्मशान आघात अनाभिगमने वा द्विजगुरुसुरयतिपूज्याभिघर्षणे वा धर्माख्यानव्यातिक्रमे वा अन्यस्य वा कर्मणो प्रशस्तस्य आरम्भे इति अभिघातकाला व्याख्याता भवति। त्रिविधं तु खलु उन्मादकारणं भूतानाम् उन्मादने प्रयोजनं भवति तद्यथा हिंसारतिः अभ्यर्चनं चैति तेषां तं प्रयोजनविशेषेण उन्मत्त आचारविशेषलक्षणैर्विद्यात् तत्र हिंसार्थिनो उन्माद्यमानो अग्निं प्रविशति अप्सु निमज्जति स्थलाच्छभ्रे वा पतति शस्त्रकषाकाष्ठलोष्ट्रमुष्टिभिर्हन्यात्मानम् अन्यच्च प्राणवर्धात्
तम आरभते किंचित तम असाध्यम विद्यात साध्यम पुनर्द्वा वितरो। तयोः साधनानि मन्त्रम् औषधि मणि मंगल बलि उपहार होम नियम व्रत प्रायश्चित उपवास स्वस्तेन प्रणिपात गमनादिति। एवमेते पंच उन्मादा व्याख्याता भवन्ति। ते तु खलु निजागन्तु विशेषेण साध्यासाध्य विशेषेण च प्रविभज्यमानाः पंच सन्तो द्वावेव भवतः तौ च परस्परम् अनुबध्निताः कदाचित् यथोक्त हेतु संसर्गात् तयोः संसृष्टमेव पूर्वरूपं भवति संसृष्टमेव च लिङ्गं। तत्र असाध्यसंयोगं साध्यासाध्यसंयोगं च असाध्यं विद्यात् साध्यं तु साध्यसंयोगं तस्य साधनं साधनसंयोगम् एव विद्यादिति भवति च अत्र। नैव देवा न गन्धर्वा न पिशाचा न राक्षसाः न च अन्ये स्वयं क्लिष्टम् उपक्लिशन्ति मानवं ये तु एनम् अनुवर्तन्ते क्लिश्यमाणं स्वकर्मणा न स तद्हेतुकः क्लेशो न हि अस्ति कृतकृत्यता। प्रज्ञापराधात् सम्भूते व्याध्यौ कर्मज आत्मनः न अभिसं सेद् युवा युद्धो देवान्न पितृणापि राक्षसान् आत्मानम् एव मन्येत कर्तारं सुखदुःखयोः तस्मात् श्रेयस्करम्मार्गं प्रतिपद्येत् नु तर्सेत् देवादीनाम् अपचितिर्हितानां च उपसेवनं ते च तेभ्यो विरोधश्च सर्वम् आयत्तमात्मनि। तत्र श्लोकः सङ्ख्यानिमित्तं प्रागरूपं लक्षणं साध्यतान च उन्मादं निदाने अस्मिन् क्रियासूत्रं च भाषितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने उन्मादनिदानं नाम सप्तमोऽध्यायः। अष्टमोऽध्यायः अथातो अपस्मारनिदानं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। इह खलु चत्वारो अपस्मारा भवन्ति वातपित्तकफसन्निपातनिमित्ताः तम् एवं विधानं प्राणभृतां क्षिप्रम् अभिनिर्वर्तयन्ते तद्यथा रजः तमोप्याम् उपहत चेतसाम् उद्धान्त विषम बहुदोषाणां समलविकृतो उपहितानि आशुचिन्याभ्यवहारजातानि वैषम्य उक्तेन उपयोगविधिन उपयुञ्जानानां तन्त्रप्रयोगम् अपि च विषमम् आचारताम् अन्याश्च शरीरचेष्टा विषमः समाचरताम् अति उपक्षयाद्वा दोषाः प्रकुपिता रजस्तमोभ्याम् उपहत चेत् समान्तरात्मनः श्रेष्ठतम आयतनं हृदयम् उपसृत्योपरि तिष्ठन्ते तथा इन्द्रियायतनानि च तत्र च अवस्थिताः सन्तो यदा हृदयम् इन्द्रिय आयतनानि चेरिताः कामक्रोधभयलोभ मोहहर्षशोकचिन्ता उद्वेगादिभिः सहसा अभिपूरयन्ति तदा जन्तु अपस्मरति। अपस्मारं पुनः स्मृतिबुद्धिसत्त्वसंप्लवाद् विभत्सचेष्टाम् अवस्थिकं तमःप्रवेशम् आचक्षते तस्य माणि पूर्वरूपाणि भवन्ति तद्यथा भ्रुव्युदासः सततम् अक्षुणोर्वैकृतम् अशब्दश्रवणं लालासिंहाणप्रस्रवणम् अनन्न अभिलाषणम् अरोचक अविपाकौ हृदयग्रहा कुक्षैः आटोपौ दौर्बल्यम् अस्थिभेदो अङ्गमर्दो मोहस्तमसो दर्शनं मूर्छा भ्रमश्च अभीक्षणं स्वप्ने च मदन अर्थ व्यधन व्यथन वेपन पतनादिनि इति। ततो अनन्तरम् अपस्मार अभिनिर्वृत्तिरेव तत्रेदम् अपस्मार विशेषविज्ञानं भवति तद्यथा अभीक्षणम् अपस्मरन्तं क्षणेन संज्ञां प्रतिलभमानम् उत्पिण्डिताक्षम् अस्रां विलप्नतम् उद्मन्तं फेनम् अतीव अध्मात् ग्रीवम् अविद्धशिरस्कं विषमविनितङ्गा अङ्गुलेम् अनवस्थितपाणिपादम् अरुणपरुषश्यावनखनयनवदनत्वचम् अनवस्थितचपलपरुषरूक्षरूपदर्शनं वातलानुपशयं विपरीतोपशयं च वातेन अपस्मरन्तं विद्यात् अभीक्ष्णम् अपस्मरन्तं क्षणेन संज्ञां प्रतिलभप्राणम् अवकूजन्तम् आस्फालयन्तं भूमिं हरितहरिद्रताम्रनखनयनवदनत्वचं रुधिरोक्षितोग्रभैरव दीप्त रुषितरूपदर्शनं पित्तला अनुपशयं विपरीतोपशयं च पित्तेन अपस्मरन्तं विद्यात् चिराद् अपस्मरन्तं चिराच्च संज्ञां प्रतिलभमानं पतन्तम् अनतिविकृतश्रेष्ठं लालामुध्वन्तं शुक्लनखनयनवदनत्वं शुक्लगुरुस्निग्धरूपदर्शनं श्लेष्मल अनुपशयं विपरीत उपशयं च श्लेष्माण अपस्मरन्तं विद्यात् समवेतत् सर्वलिङ्गपस्मारं सान्निपातिकं विद्यात् तम् असाध्यम् आचक्षते इति चत्वारो अपस्मारं व्याख्यातः। तेषाम् आगन्तुः अनुबन्धो भवति एव कदाचित् तम् उत्तरकालम् उपदेक्षामः तस्य विशेषविज्ञानं यथोक्त लिङ्गैः लिङ्गाधिक्यं दोषलिङ्गानुरूपं च किञ्चित्
हितान्यापस्मराभ्यस्तीक्ष्णानि संशोधनानि उपशमनानि च यथास्वं मन्त्रादिनी च आगन्तु संयोगे। तस्मिन् हि दक्षाध्वरध्वंसे देहिनां नानादिक्षु विद्रवताम् अभिद्रवन् तरण धावन प्लवन लङ्घनाद्यैः हविक्षोभनैः पुरा गुल्मोपतिर्भूत हविष्प्राशात् प्रमेहकुष्ठानां भयत्रासशोकैः उन्मादानां विविधभूताशु चिसंस्पर्शात् अपस्माराणां ज्वरस्तु खलु महेश्वरललाटप्रभवाः। तव सन्तापाद्रक्तपित्तम् अतिव्यवायात् पुनः नक्षत्रराजस्य राजक्ष्मेति भवन्ति च। अत्र अपस्मारो हि वातेन पित्तेन च कफेन च चतुर्थः सन्निपातेन प्रत्याख्येयस्तु अविधाः साध्यांस्तु विषजाः प्रान्त्याः साध्यन्ति समाहिताः। तीक्ष्णैः संशोधनैश्चैव यथा संशमनैः अपि यदा दोषनिमित्तस्य भवत्य आगन्तुरन्वयाः तदा साधारणं कर्म प्रवदन्ति विषक्विदाः सर्वरोगविशेषज्ञाः सर्व औषधविशारदाः विषक्सर्वामयान् हन्ति न च मोहं निगच्छति इति एतदखिलेन उक्तं निदानस्थानम् उत्तमं। निदानार्थकरो रोगास्य उपलभ्यते तद्यथा ज्वरसन्तापादरक्तपित्तम् उदीर्यते रक्तपित्ताज्वरस्ताभ्यां शोषश्च उपजायते प्लीहाभिर्वृद्ध्या जठरं जठराश्चोथ एव च अर्शोभ्य जठरं दुःखं गुल्मश्च अपि उपजायते प्रतिशायात् भवेत् कासः कासात् सञ्जायते क्षयः क्षयो रोगस्य हेतुत्वे शोषस्य उपलभ्यते। ते पूर्वं केवला रोगाः पश्चात् हेत्वर्थकारिणः उभयार्थकरा दृष्टास्तथैव एकार्थकारिणः कश्चिद्भिरोगारोगस्य हेतुर्भूत्वा प्रशाम्यति न प्रशाम्यति चपि अन्यो हेत्वर्थः कुरुतेऽपि च एवं कृच्छ्रतमां नृणां दृश्यन्ते व्याधिसङ्कराः प्रयोगपरिशुद्धत्वात् तथा च अन्योन्यसम्भवात् प्रयोगाशमयेत् व्याधिं यो अन्यम् उदीरयेत् नासौ विशुद्धा शुद्धस्तु शमयेत्यो न कोपयेत्। एको हेतु अनेकस्य तथैकस्य एक एव हि व्याधि एकस्य च अनेकौ बहूनां बहुवोऽपि च ज्वरभ्रमप्रलापाद्या दृश्यन्ते रुक्षहेतुजः रुक्षेण एकेन चपि एको ज्वर एव उपजायते हेतुभिर्बहुभिश्चैको ज्वरो रुक्षादिभिर्भवेत् वृक्षादिभिर्ज्वराद्याश्च व्याधयः सम्भवन्ति। लिङ्गं च एकम् अनेकस्य तथैव एकस्य लक्ष्यते बहून्येकस्य च व्याधिर्बहूनां स्युर्बहूनि च विषम आरम्भमूलानां लिङ्गम् एकं ज्वरोमतः ज्वरस्य एकस्य च एकाः सन्तापो लिङ्गमुच्यते विषम आरम्भमूलैश्च ज्वर एको निरुच्यते लिङ्गैः एतैः ज्वर श्वासहिक्काद्या सन्ति चामयाः एका शान्तिरनेकस्य तथैव एकस्य लक्ष्यते व्याधेः एकस्य चानेका बहूनां बहुव्य एव च शान्तिरामाशयोत्थानां व्याधीनां लङ्घनक्रिया ज्वरस्य एकस्य च एका शान्तिर्लङ्घनमुच्यते तथा लघ्वाशनाद्याश्च ज्वरस्य एकस्य शान्तयः एताश्चैव ज्वरश्वासहिक्कादीनां प्रशान्तयः सुखसाध्याः सुखोपायाः कालेन अल्पेन सन्त्यते सन्त्यते कृच्छ्रसाध्यस्तु यत्नेन महता चिरात् याति नाशेषतां व्याधि असाध्यो याप्यसंज्ञिताः परोस्साध्या क्रिया सर्वा प्रत्याख्येयोति वर्तते न साध्या साध्यतां याति साध्यो याति तु असाध्यतां पादापचाराद्वै एव आदौ यान्ति भावान्तरं गतः वृद्धिस्थानक्षयावस्थां रोगाणाम् उपलक्षयेत् सुसूक्ष्माम् अपि च प्राज्ञो देह अग्निबलचेतसां व्याध्यावस्थाविशेषेण हि ज्ञात्वा विचक्षणः तस्याम् अवस्थायां चतुश्रेयः प्रपद्यते प्रायः तिर्यग्गता दोषा क्लेशयन्त्य आतुरांश्चिरं तेषु न त्वरया कुर्यात् देह अग्निबलवित्क्रियां प्रयोग हि क्षपयेद्वा तान् सुखं वा कोष्ठमानयेत् ज्ञात्वा कोष्ठप्रपन्नांस्तान् यथासन्नं हरेत् बुधः। ज्ञानार्थं यानि च उक्तानि व्याधिलिङ्गानि सङ्ग्रहे व्याधिस्ते तदात्वे तु लिङ्गानि इष्टानि नामयाः विकाराः प्रकृतिश्च एव द्वयं सर्वं समासतः तद्वेतुषघं हेतोः अभावत्नानुवर्तते। तत्र श्लोकः हेत्वः पूर्वरूपाणि रूपाणि उपशयस्तथा सम्प्राप्तिः पूर्वम् उत्पत्तिः सूत्रमात्रं चिकित्सितात् ज्वरादीनां विकाराणाम् अष्टानां सान्त्यतान च पृथक् एकैकशश्चोक्ता हेतुलिङ्गोपशान्तयः हेतुपर्यायनामानि व्याधीनां लक्षणस्य च निदानस्थानम् एतावत् सङ्ग्रहेण उपदिश्यते इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने अपस्मारनिदानं नाम अष्टमोऽध्यायः निदानस्थानं समाप्तम्। आतुर्रक्षास्तोत्र कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनु
मन्यताम नागा पिशाच गंधर्वा पितरो यक्षराक्षस अभिद्रवंति ये त्वान् ब्रह्माद्या ग्रंथु तान् सदा पृथिव्याम अंतरिक्षे च ये चरन्ति निशाचरा दिक्षु वास्तु निवासाश्च पान्तु त्वान् ते नमस्कृता पान्तु त्वान् मुनयो ब्राह्म्य दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागरा अग्निरक्षतु ते जिह्वा प्राणान् वायुस्तथैव च सोमो व्यानम् अपानन्ते पर्जन्य अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलम् चक्षुशूर सूर्य दिशश्रोत्रे चंद्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्वप्यायन्त्यापो रोमाणि ओषधयस्तथा आकाशं खाणिते पान्तु देहं तव वसुन्धरा वैश्वानरशिर पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एता देहे विशेषेण तव नित्या हि देवता एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।